नमस्ते शुभसन्ध्या। तो OSSTT विंशति द्वाविंशति वर्षस्य प्रथमसत्रार्थं ये केऽपि सिद्धतां कुर्वन्तः सन्ति तेषां कृते इदं सत्रम् अत्यन्तं महत्त्वपूर्णम् अस्ति। सत्रे अस्माभिः चर्चायाः यः विषयवस्तु भवति तद्भवति भाषाशिक्षणस्य कौशलानां सम्पर्के। पूर्वसत्रेषु वयं संस्कृतभाषायाः महत्त्वम् उद्देश्यम् एतेषु विषयेषु चर्चां कृतवन्तः आसन्। अद्य वयं भाषाशिक्षणस्य चत्वारि यानि कौशलानि सन्ति, यथा श्रवणं, भाषणं, पठनं, लेखनम्, एतेषु विषयेषु चर्चामेव कुर्मः एव। पूर्वं संस्कृतशिक्षणस्य सामान्य उद्देश्य महत्त्वं विषये अभवत् चर्चा। माध्यमिकस्तरे संस्कृतशिक्षायाः महत्त्वं द्वितीयभागं तु न चर्चां कृतवन्तः। तृतीयं चतुर्थं भागमपि चर्चया सत्रस्य आरम्भः अद्य भवति एव। तर्हि यदि भवन्तः अत्र नूतनाः सन्ति, भवन्तः तु अत्र सब्स्क्रैब् कर्तुम् अर्हन्ति। पुनश्च संस्कृतनियुक्तिसम्पर्कीयसूचना प्राप्तुमपि भवन्तः इन्स्टाग्राम् मध्ये माम् अनुकरणं कर्तुम् अर्हन्ति। PDF इत्यादिकं प्राप्तुं भवन्तः टेलिग्राम् मध्ये प्रविष्टुम् अर्हन्ति। ततः भवन्तः प्रत्येकविषयस्य PDF अपि मुक्तरूपेण प्राप्स्यन्ति। यदा पश्यन्तु, एकः बालः, केवलं बालः इति न, लघुबालानां कृते एव अस्ति, अन्यथा अन्ये जनाः अपि तथैव आचरन्ति। बालानां प्रतिदिनं यदि वयं कौशलानां विषये पश्यामः, एकः बालः प्रतिदिनं 45 इत्युक्ते 45, क्षम्यताम् एकं क्षणं, 45% सः किं करोति, केवलम् एव शृणोति। तदनु किं करोति, वदति कति प्रतिशतम् इत्युक्ते 35, 35% वदति। परवर्ती समये केवलम् अधिकाधिकः सः 20% पठति अथवा लिखति। नाम केचन लिखन्ति, केचन पठन्ति। अतः द्रष्टुमत्र पारयामः, अधिकप्रतिशतं कुत्र भवति इत्युक्ते श्रवणक्षेत्रे एव। अतः एतद् वक्तुं शक्नुमः यत् श्रवणकौशलस्य बालस्य विकासः नित्यन्तः करणीयः इति। अतः भाषाशिक्षणसन्दर्भे अस्माकं सर्वदा ध्यानं कुत्र भवेत्, प्रारम्भिकसमये छात्रस्य श्रवणकौशलस्य विकासः भवेत्, परवर्तिसमये भाषणकौशलस्य, तृतीये पठनकौशलस्य, चतुर्थे लेखनकौशलस्य विकासः भवेत् इति नियमः तत्र अस्ति। वयं भाषाशिक्षणं किमर्थं कुर्मः, एतदपि आवश्यकं भवति। किमर्थं वयं भाषां पाठयामः, किमर्थं वयं भाषां पठामः। अत्र वदति श्रवणात् प्रयोगं प्रति शिक्षणम् इति उच्यते। इत्युक्ते प्रारम्भिकसमये अस्माकं किं भवति, श्रवणं भवति, श्रवणात् परं शिक्षणम् इति, श्रवणात् प्रयोगं प्रति, क्षम्यतां, श्रवणात् परं यत् कार्यं यदा कर्तुं वयं गच्छामः तदेव उच्यते प्रयोगः इति। अर्थात् श्रवणात् प्रयोगं प्रति यत् चलति, या प्रक्रिया चलति तदेव उच्यते किं नाम शिक्षणम् इति। शिक्षणम् इत्युक्ते किं, श्रवणतः प्रयोगपर्यन्तं यत् कार्यं प्रचलति तदेव उच्यते शिक्षणम् इति। शिक्षणकौशलं यदि वयं मुख्यरूपेण पश्यामः, तद् शिक्षणं किं भवति, द्विविधं भवति। एकं मौखिकम्, अपरं भवति लिखितं। तर्हि मौखिकं नाम किं, लिखितं नाम किं, तदपि भिन्नरूपेण भवति। ग्रहणात्मक इति एकः भागः भवति, पुनश्च अभिव्यक्त्यात्मकः अपि इति एकः भागः भवति। ग्रहणात्मकमध्ये छात्रः किं करोति, विषयस्य ग्रहणं करोति, अभिव्यक्तिमध्ये परिप्रकाशनं करोति। ग्रहणकौशलं द्विविधं भवति। एकम् अस्ति श्रवणद्वारा छात्रः विषयवस्तु ग्रहीतुं शक्नोति, पुस्तकं पठित्वा अपि विषयवस्तुं ग्रहीतुम् अर्हति। अतः ग्रहणकौशलम् अपि द्विविधं भवति। अभिव्यक्तिकौशलं पश्यन्तु, प्रारम्भिकसमये अस्ति भाषणं, द्वितीये अस्ति लेखनम्। अतः भवन्तः द्रष्टुमत्र पारयन्ति, अभिव्यक्ति इत्युक्ते स्वस्य समस्यां वक्तुमेव कौशलद्वयं भवति। एकमस्ति भाषणं, द्वितीयम् एकमस्ति लेखनम्। अतः अत्र वक्तुं शक्नुमः एव ग्रहणात्मककौशलं द्वयम्, अभिव्यक्त्यात्मककौशलमपि द्वयम् इति। अर्थात् कति कौशलानि सन्ति, ग्रहणात्मकद्वयम्, अभिव्यक्त्यात्मकद्वयम्, अर्थात् चत्वारि कौशलानि सन्ति इति वक्तुं शक्नुमः एव। अत्र ग्राफ् माध्यमेन अपि भवन्तः द्रष्टुम् अर्हन्ति। मौखिकभाषा पश्यन्तु, श्रवणं भवति एका मौखिकभाषा, भाषणमपि मौखिकभाषा अस्ति। तद्वदेव लिखिता विभाषा का भवति इत्युक्ते पठनम् अस्माकं लिखितभाषा, लेखनमपि अस्माकं किं भवति, लिखितभाषा एव भवति। भाषाशिक्षणं मुख्यतः द्विविधः, किं किं, लिखितम्, अन्यमेकं मौखिकं। मौखिकभाषा भवति श्रवणं, भाषणं, लिखितभाषा भवति पठनम् अथवा लेखनम् इति। तर्हि अग्रे सरामः। छात्रः ऊर्ध्वगतिं प्राप्तुं कदा शक्नोति इत्युक्ते, यदि छात्रं वयं बाल्यकालात् प्रारम्भिकसमये श्रवणकौशलस्य विकासं कुर्मः, परवर्तिसमये भाषणकौशलस्य, तृतीये पठनकौशलस्य, चतुर्थस्थाने लेखनकौशलस्य, यदि एवं गच्छामः तर्हि छात्रः किं करोति, ऊर्ध्वगतिं प्राप्नोति एव। यथा अस्माकं मातृभाषा, येषां मातृभाषा ओडिया अस्ति, तर्हि प्रारम्भिकसमये स्वगृहपरिवेशे ओडियाभाषां श्रुतवन्तः। यथा मातरः वदन्ति मा इति, प्रारम्भिकसमये प्रथमपदं ततः श्रुतवन्तः। द्वितीय परवर्तिसमये किं भवति, भाषणम् इति,
भाषण इति स्थाने वयं किं दृष्टवन्तः, किन्तु अन्यभाषा पश्यन्तु, यथा भवन्तः संस्कृतभाषां पश्यन्तु अथवा आङ्ग्लभाषां पश्यन्तु। आङ्ग्लभाषां संस्कृतभाषाक्षेत्रे किं भवति, प्रारम्भिकसमये एव अस्माकं किं भवति, विद्यालयं भवन्ति यदा संस्कृतं पठितुं गच्छन्ति अथवा आङ्ग्लभाषा पठितुं गच्छन्ति, तत्र प्रारम्भिकसमये तत्र वर्णलेखनस्य एव आरम्भः भवति। यथा आङ्ग्लभाषामध्ये ए अथवा संस्कृतभाषामध्ये अ इति लेखनकार्यं प्रारम्भिकसमये प्रारम्भः भवति। अनन्तरं पुस्तकं पठितुं सः वदति। परवर्तिसमये भाषणस्य एव अवकाशः नास्ति, मातृभाषाद्वारा भाषणं भवति, किन्तु लेखनकार्यं चलति, किम् अनन्तरं भवति श्रवणकार्यं चलति। अतः वक्तुं शक्नुमः किमत्र वयं, नाम एवं प्रकारेण यदि चलामः, लेखनं पठनं भाषणं श्रवणं, तर्हि अस्माकं गतिः अधोगतिः भवति। किन्तु यदा किं कुर्मः, यथा मातृभाषा हिन्दीभाषामपि पश्यन्तु, प्रारम्भिकसमये हिन्दीभाषां भवन्तः दूरदर्शनात् शृण्वन्ति, द्वितीय भवन्तः भाषया वार्तां कर्तुं शक्नुवन्ति, तृतीय भवन्तः हिन्दीभाषां पठितुम् अर्हन्ति, चतुर्थे सोपाने भवन्तः हिन्दीभाषया लेखितुं शक्नोति। नाम एतत् सोपानानुसारं गच्छन्ति, तेन कारणेन भाषाक्षेत्रे अपि बहूनां दक्षता भवति। तथैव मातृभाषाक्षेत्रे भवति, किन्तु अन्यभाषाक्षेत्रे एषा एका समस्या भवति। अतः तथैव अद्य वयं श्रवणकौशलविषये एव अधिकाधिकचर्चां कुर्मः एव। कौशलानां तु महत्त्वविषये ज्ञातवन्तः, किमर्थं प्रारम्भिकसमये पाठनीयम् एतत्तु ज्ञातवन्तः एव, तस्य मनोवैज्ञानिकदृष्टिः अपि किमस्ति तदपि ज्ञातवन्तः। प्रारम्भिकसमये श्रवणकौशलम् इति अस्ति, तदेव द्रष्टव्यं। श्रवणम् इति शब्दः केन सह सम्बन्धितः भवति इत्युक्ते कर्णेन सह। कर्णाभ्यां ध्वनिग्रहणं श्रवणम् इति उच्यते। कर्णाभ्याम् इत्युक्ते कर्णद्वारा ध्वनिग्रहणं यद् भवति तद् किम् उच्यते, श्रवणम् इति उच्यते। यथा भवन्तः उपविशन्ति, चर्चां कुर्वन्ति, तस्मिन् समये यदि कुत्रचित् बहु उच्च ध्वनिद्वारा एकः शब्दः आगच्छति, तत् किं भवति एव, ध्वनिग्रहणम्। अतः कर्णाभ्यां ध्वनिग्रहणं किम् उच्यते, श्रवणम् इति उच्यते। श्रवणकौशलं भाषायाः प्राथमिककौशलं भवति। यदि अस्माकं प्राथमिककौशलं किम् अस्ति चेत् तत् किं भवति एव, श्रवणकौशलं। श्रवणकौशलं किं भवति, भाषायाः प्राथमिककौशलम् एव भवति। परवर्तिबिन्दुः अस्ति, श्रवणात् परमेव अर्थ अवबोधात्मिकशक्तिः जायते। एकं शब्दं भवन्तः प्रारम्भिकसमये किं कुर्वन्ति, शृण्वन्ति, तद् श्रवणात् परं किं भवति, तस्य शब्दस्य अर्थ अवबोधं भवतामेव भवति एव, अर्थबोधनशक्तिः एव वृद्धिः भवति एव। परवर्तिसमये अस्ति, अर्थबोधस्य वाधकः श्रोता वक्ताश्च। अर्थ यदि अवबोधः न भवति, तत्र मुख्यकारणं किं भवति, श्रोता भवति अथवा वक्ता भवति। यदि यः श्रोता अस्ति तस्य यदि कर्णे कापि समस्या अस्ति अथवा तस्य श्रवणक्षेत्रे यदि समस्या भवति, तर्हि श्रोता किं भवति, शब्दस्य अर्थं तस्य बोधनमेव न भवति, अवगच्छन्ति इति चिन्तयामि। एतत् पङ्क्तिं पश्यन्तु, तत्र पङ्क्तिमध्ये किं वदति, अर्थ अवबोधस्य बाधकः श्रोता वक्ता च। यदि शब्दमस्ति तस्य अर्थं यदि एकः वक्ता न सम्यक् रूपेण यदि न वदति, तर्हि श्रोता तस्य अर्थं ज्ञातुं न पारयति। तत्रैव भवति श्रोतयः यदि कुत्रचित् कर्णे यदि समस्या भवति, तत्रापि कथनस्यपि लाभदायकं न भवति। श्रवणकार्यं प्रदूषणेन अध्यापनं मूल्याङ्कनं च न्यूनं करोति। श्रवणकार्यं प्रदूषणेन, यदि श्रवणकार्यं वयं कुर्मः, तत्र यदि अधिकध्वनिः इत्यादिकं भवति, अध्यापने अपि समस्या भविष्यति, तत्र मूल्याङ्कने अपि अस्माकं किं न्यूनता आगमिष्यति एव। एतत् किञ्चन नाम श्रवणस्य एव काञ्चन बिन्दवः सन्ति। श्रवणकौशलस्य विकासस्य लक्ष्यं किमस्ति पश्यन्तु। श्रवणकौशलस्य विकासे काञ्चन साधनानि सन्ति। यथा भवन्तः गुरुमुखात् श्रुत्वा एकः छात्रः स्वस्य श्रवणदक्षतां वृद्धिं कर्तुम् अर्हति। परिवारसदस्यानां मुखात्, परिवारसदस्यानाम् अपि वार्तां कृत्वा अपि तत्र किं, परिवारसदस्यानां मुखात् अपि वार्तां श्रुत्वा अपि श्रवणकौशलस्य विकासं भवितुम् अर्हति। आकाशवाणीतः सम्भवति, दूरवाणीतः सम्भवति, ध्वनिमुद्रणयन्त्रतः अपि छात्राः किं कर्तुं शक्नुवन्ति, श्रवणकौशलस्य विकासं कर्तुम् अर्हन्ति। ध्वनिविस्तारकयन्त्रतः अपि छात्राणां किं भवितुम् अर्हति, नाम श्रवणकौशलस्य विकासः भवितुम् अर्हति। लक्ष्यमत्र किमस्ति पश्यन्तु, ह्रस्व दीर्घ प्लुत वर्णानाम् उच्चारणम्। अत्र श्रवणकौशले किमस्ति, ह्रस्व दीर्घ प्लुत एतेषां वर्णानां सम्यक् रूपेण उच्चारणमेव अस्माकं किमस्ति, मुख्यं लक्ष्यमेव अस्ति। ह्रस्ववर्णस्य उच्चारणं कीदृशं भवेत्, दीर्घवर्णस्य उच्चारणं कीदृशं भवेत्, प्लुतवर्णानाम् उच्चारणं कीदृशं भवेत्, एतत् त्रयं तत्रापि लक्ष्यत्रयं भवति। अल्पप्राण महाप्राणवर्णयोः प्रभेदः पश्यन्तु। अस्माकं वर्णप्रकरण इति सम्पर्के अहम् एकं स्वतन्त्रं वीडियो कृतवान् एव, तद् भवन्तः द्रष्टुम् अर्हन्ति। शब्दद्वयं भवति, नाम अल्पप्राणः इति वर्णाः सन्ति, महाप्राणः इति वर्णाः सन्ति। एतयोः वर्णयोः मध्ये प्रभेदः अपि अस्माकं दर्शनीयं छात्राणां पुरतः। पुनश्च अस्ति तालव्यस, दन्त्यस, मूर्धन्यस। एते त्रयाणां सवर्णस्य अपि सम्यक् रूपेण उच्चारणं कथं भवति तदपि पाठनीयः एव।
मीमांसादर्शने अपि एकः वाक्यमपि तत्र प्रसिद्धं भवति, स्तोत्रग्रहणे हि लोके शब्दप्रसिद्धः। श्रोत्रग्रहणे हि लोके, लोके अर्थात् संसारे स्तोत्रग्रहण मध्ये किं प्रसिद्धः भवति, शब्दः एव प्रसिद्धिः भवति। कस्य नाम वक्तव्यमस्ति एतत्, महर्षिजैमिनी एव। एतद् वाक्यं स्मरणे स्थापयन्तु, स्तोत्रग्रहणे हि लोके शब्दप्रसिद्धः इति। श्रवणकौशलस्य विभागीकरणं कृत्वा इदानीं तस्मिन् विषये सामान्यतया चर्चां कुर्मः। श्रवणकौशलं मुख्यतः कतिविधम् इति प्रश्नः कदाचित् आगच्छति। श्रवणकौशलं मुख्यतः द्विविधं भवति, एकं सामान्यश्रवणं, द्वितीयं भवति चयनात्मकश्रवणम् इति। सामान्यश्रवणम् इत्युक्ते किं, कक्षे स्वल्पस्मरणशक्तिसम्पन्नः छात्रः शिक्षकस्य मुखनिसृतवाणीं वारं वारं श्रुत्वा सम्यक् ज्ञानं प्राप्नोति, तदेव भवति सामान्यश्रवणम् इति। सामान्यश्रवणं नाम किं, स्वल्पस्मरणशक्तिः, यथा भवन्तः सर्वे अपि कुशाग्रछात्राः इति न, केचन मध्यमछात्राः भवन्ति, केचन दुर्बलाः भवन्ति, केचन उत्तमछात्राः भवन्ति। अतः अत्र किं भवति, उत्तमम् इत्युक्ते कुशाग्रछात्रः इति वदति एव। कक्षायां तथैव स्वल्पस्मरणशक्तिसम्पन्नः यः छात्रः अस्ति, शिक्षकस्य मुखनिसृतवाणीं वारं वारं श्रुत्वा किं करोति, सम्यक् ज्ञानं प्राप्नोति। यतोहि सः तदैव वाणीं वारं वारं शृणोति, अतः उत्तमरूपेण ज्ञानं प्राप्नोति। तदेव किम् उच्यते, सामान्यश्रवणम् इति उच्यते। सामान्यरूपेण श्रुत्वा तदेव एकं विषयं वारं वारं श्रुत्वा तत् किं तस्य स्मरणे भवति, अतः तद् उच्यते सामान्यश्रवणं। सामान्यश्रवणमपि किं भवति, पञ्चविधं भवति। एतत् स्मरणे स्थापयन्तु। प्रारम्भिकसमये अस्ति पर्याप्तश्रवणं, द्वितीयः अस्ति शान्तचित्तश्रवणं, तृतीयः अस्ति एकाग्रश्रवणं, चतुर्थः भवति अनौपचारिकश्रवणं, पञ्चमः अस्ति बाधाहीनश्रवणम्। एवं प्रकारेण श्रवणं किं भवति, पञ्चभागेषु विभक्ताः सन्ति एव। श्रवणं किं भवति, मुख्यतः द्विविधं भवति। तत्रापि नाम भवति किं, सामान्यश्रवणं पुनश्च चयनात्मकश्रवणं। सामान्यश्रवणम् इत्युक्ते किं भवति, शिक्षकस्य अथवा गुरुमुखात् एकं बालः वारं वारम् एकं विषयं श्रुत्वा तस्य मनसि स्थापयति, तदपि सामान्यश्रवणं पञ्चभागेषु विभक्तः। एकं सामान्यश्रवणं, द्वितीयं क्षम्यतां पर्याप्तश्रवणं, शान्तचित्तश्रवणम्, एकाग्रश्रवणम्, अनौपचारिकश्रवणं, बाधाहीनश्रवणम्। एवं प्रकारेण पञ्चभागेषु सामान्यश्रवणं विभक्तः अस्ति एव। प्रत्येकेषु विषये सामान्यरूपेण चर्चां कुर्मः। पर्याप्तश्रवणं नाम किम्, एकं विषयं वारं वारं श्रवणं, तदेव उच्यते पर्याप्तश्रवणम् इति। इत्युक्ते एकं विषयं यदि भवन्तः किं कुर्वन्ति, वारं वारं शृण्वन्ति, तद् किम् उच्यते, पर्याप्तश्रवणं। द्वितीयमस्ति शान्तचित्तश्रवणम्। एतद् बिन्दुदृष्ट्या भवन्तः ज्ञातुं पारयन्ति। शान्तचित्तश्रवणं, चित्त इत्युक्ते मनः, शान्त इत्युक्ते यद् शान्तः भवति। छात्रः स्थिरमनसि यदि एकं विषयं पठति तर्हि अवबोध्यविषये अपि किं भवति, बोधगम्यः भवति। अहं किं करोमि, संस्कृतं संस्कृतेन पाठयामि, अतः किं भवति, येषां किं भवति, बोधनमपि न भवति, ते अपि अत्र किं कर्तुम् अर्हन्ति, वारं वारम् एतद् दृष्ट्वा अपि वारं वारं श्रुत्वा अपि तेषां मनसि अपि किं भवति, अवबोध्यविषये अपि बोधनं भवति एव। अतः अत्र वक्तुं शक्नुमः, शान्तचित्त इत्युक्ते तदर्थं किं करणीयं, शान्तरूपेण श्रवणीयमेव। परवर्तिसमये अस्ति एकाग्रश्रवणम्। एकाग्रश्रवणं विषये किं वदति, न शिक्षकम् अभितः उपविश्य इन्द्रियान् एकीकृत्य यत् श्रवणं भवति तद्भवति एव एकाग्रश्रवणम्। इत्युक्ते एकः छात्रः किं भवति नाम, शिक्षकस्य अग्रतः उपविशति, अग्रतः उपविश्य सः किं करोति, सम्यक् रूपेण शिक्षकः यत् किमपि पाठयति तद् इन्द्रियान् एकत्रीकृत्य एव तदेव उपविश्य शृणोति केवलं, तदेव उच्यते एकाग्रश्रवणं। यदा छात्राः किं कुर्वन्ति, प्रार्थनागृहे भवन्ति, प्रार्थनागृहे यदा भाषणं शृण्वन्ति तस्मिन् समये ते एकाग्रमनसि शृण्वन्ति एव। प्रार्थनागृहे अथवा सभागृहे उपविश्य यदा छात्राः भाषणं शृण्वन्ति तदेव भवति एकाग्रश्रवणम् इति। परवर्तिसमये अस्ति अनौपचारिकश्रवणम्। अनौपचारिकश्रवणं किमस्ति, विषयबहिर्भूतः भवति किन्तु पाठसम्पर्कीयः। यथा उदाहरणानि अहं वदामि, कदा कदा कक्षामध्ये किं भवति, सः किं भवति, अस्माकं पाठ्यविषयात् भिन्नः भवति किन्तु पाठेन सह सम्पर्कितः अस्ति, तादृशो विषयः किं भवति, अनौपचारिकं। यथा तत्र भवन्तः नाटकानि अथवा कथाः वक्तुं, पञ्चतन्त्रस्य कथाः वक्तुं शक्नोति, अथवा नाटकानि अपि तत्र उदाहरणरूपेण स्थापयितुम् अर्हति। अतः अनौपचारिकश्रवणे किं भवति, विषयबहिर्भूतः भवति, यदि पाठ्यसम्पर्की अस्ति चेत् तत् किम् उच्यते, अनौपचारिकश्रवणम् इति। परवर्तिसमये अस्ति बाधाहीनश्रवणं। शब्दप्रदूषणस्थाने उपविश्य पठनं, यत्र शब्दः नास्ति तादृशेषु स्थानेषु उपविश्य यदि पठनं चलति तत् किम् उच्यते, बाधाहीनश्रवणम् इति। परवर्ती समये अग्रे गच्छामः। एतत् ज्ञातवन्तः एव, सामान्यश्रवणस्य पञ्चभागाः सन्ति, यथा पर्याप्तश्रवणं, शान्तचित्तश्रवणम्, एकाग्रश्रवणम्, अनौपचारिकश्रवणं, बाधाहीनश्रवणम्। एवं प्रकारेण एते पञ्चभागेषु विभक्ताः एव सन्ति एव। अग्रे पश्यामः, अग्रे किम् अस्ति, अग्रे अस्ति चयनात्मकश्रवणम् इति। श्रवणम् अहम् उक्तवान्,
पूर्वमेव श्रवणं द्विविधम्, एकमस्ति सामान्यश्रवणं, द्वितीयमस्ति चयनात्मकश्रवणं। तर्हि एतत् किम् अस्ति? चयनात्मकश्रवणम् इति। सामान्यश्रवणं पञ्चभागेषु विभक्ता आसन् एव, तेषां विषये तु वयं चर्चां कृतवन्तः एव। इदानीं चयनात्मकश्रवणविषये चर्चां कुर्मः एव। पाठनकाले शिक्षकः मुखनिसृत कांश्चन अंशान् छात्राः ग्रहणं कुर्वन्ति, यथा उदाहरणं, कथाः इत्यादि। किं भवति? शिक्षकः पाठयति, तस्मिन् समये केचन तादृशाः छात्राः सन्ति केवलं शिक्षकस्य कथामेव स्मरन्ति, अथवा उदाहरणमेव स्मरन्ति, अथवा सुभाषितमेव स्मरणे स्थापयन्ति। तदेव किम् उच्यते? चयनात्मकश्रवणम् इति। ते अंशाः परीक्षा उपयोगिनः न भवन्ति, किन्तु अनेन छात्राणां साधारणज्ञानस्य वृद्धिः भवति। कदाचित् ते विषयाः किं भवति? परीक्षा उपयोगिनः सन्ति, यतोहि शिक्षकस्य पाठनकाले एका कथा उक्ता, सा कथा कुत्र आवश्यकं भवति? किन्तु तेन किं भवति? छात्राणां साधारणज्ञानस्य एव वृद्धिः भवति। सामान्यतया ते तं विषयम् अथवा तादृशं विषयम् अवगन्तुमपि शक्नुवन्ति एव। चयनात्मकश्रवणमपि किं भवति? पञ्चभागेषु विभक्ता अस्ति, यथा समस्यामूलकः श्रवणं, नूतनश्रवणं, नूतनशब्दग्रहणं, संरचनात्मकपदग्रहणं, व्याकरणरूपः, सन्दर्भगतवाक्यम्। एवं प्रकारेण एते पञ्चभागेषु एव विभक्ताः एव सन्ति एव। समस्यामूलकं, नूतनशब्दग्रहणं, संरचनात्मकपदः, व्याकरणरूपं, सन्दर्भवाक्यम् इति। अग्रे पश्यन्तु, समस्यामूलकं किमस्ति? प्रारम्भिकसमये पश्यन्तु, समस्यामूलकम् अस्माकं पाठनकाले केचन अंशः छात्राणां कृते अत्यन्तं कष्टसाध्यं भवति, तदेव उच्यते समस्यामूलकं। वयं पाठयामः, अस्माकं पाठनसमये कांश्चन अंशाः सन्ति, केचन अंशाः भवन्ति, ते अंशाः किं भवन्ति? अत्यन्तकष्टदायकं भवति। एतादृशान् विषयान् पाठनकाले छात्रः मनयोगपूर्वकं शृणोति चेत् तदेव उच्यते समस्यामूलकं पठनं श्रवणम् इति। इत्युक्ते समस्या अस्ति, किन्तु तस्य समाधानार्थं वयं किं कुर्मः? सम्यक् रूपेण उपविश्य यदा पठामः तदेव उच्यते मनयोगपूर्वकं यदा शृणुमः तं विषयं, तदा किं भवति? समस्यामूलकम् इति। अर्थात् समस्याः समाधानं कदा भवति? यदा वयं सम्यक् रूपेण उपविश्य चिन्तनं कुर्मः। अतः समस्या अथवा कष्टविषयः अस्ति, कष्टविषयसमाधानं कथं भविष्यति? यदि नाम मनम् एकं कृत्वा यदि एकस्मिन् स्थाने उपविश्य शृणुमः एव। परवर्ती समये अस्ति नूतनशब्दग्रहणं। पूर्वमेव उक्तवान् चयनात्मक इत्युक्ते उदाहरणकथा इत्यादि। अत्र आगच्छति, किम् आगच्छति? नूतनशब्दम् आगच्छति। पठने आगतान् कठिनशब्दान् अर्थं ज्ञातुम् अत्यधिक आवेगेन शृणोति। तत्र छात्रः किं करोति? पठनसमये केचन कठिनशब्दाः आगच्छति, तेषां शब्दानाम् अर्थं ज्ञातुं सः किं करोति? अधिक आवेगेन शृणोति। यथा किलाल इति शब्दम् एकम् आगच्छति एव, विधि इति एकं शब्दम् आगच्छति, नूतनाः शब्दाः सन्ति। तान् शब्दान् किं भवति? तेषां शब्दानाम् अर्थं ज्ञातुं सः किं करोति? अत्यधिक उत्साहेन शृणोति, तदेव उच्यते नूतनशब्दग्रहणम् इति। परवर्ती समये अस्ति संरचनात्मकपदः। प्रारम्भे कठिनशब्दानाम् अर्थं छात्रः न जानाति, आवश्यकसमये व्यवहारं ज्ञात्वा तादृशं पदं रचयति। संरचना इत्युक्ते रचना इति भवति इति एतद् भवन्तः ज्ञातवन्तः एव। संरचनात्मकपदे तु किं भवति? प्रारम्भिकसमये कठिनशब्दानाम् अर्थं सः न जानाति, अतः सः किं करोति? सन्निः तस्य शब्दस्य अर्थं यदा सः जानाति, तस्मिन् समये तत् किं करोति? आवश्यकसमये वाक्यव्यवहारं कृत्वा तादृशं पदमपि सः रचयति। अत्र एकं पदमस्ति रचना इति। रचना इत्युक्ते निर्माणमेव। प्रारम्भिकसमये छात्रः किं करोति? कठिनशब्दः अस्ति, कठिनशब्दस्य अर्थं ज्ञातुम् इच्छति। कठिनशब्दस्य यदा सः अर्थं जानाति, तस्मिन् समये सः किं करोति एव? अर्थं ज्ञात्वा एव, अर्थं यदानीं सः ज्ञातवान् तस्मिन् समये तादृशं शब्दं सः रचयितुम् इच्छति अथवा तादृशं वाक्यं रचयितुम् इच्छति, तदेव उच्यते एव संरचनात्मकपद इति। परवर्षमे अस्ति व्याकरणरूपः। प्रारम्भिकसमये व्याकरणविषये तस्य ध्यानं न ददाति, किन्तु शिक्षकम् अनुकृत्य रामशब्दवत् अन्यशब्दानां प्रयोगविषये जानाति। यथा वयं विद्यालये पाठयामः, विद्यालये पाठनकाले वयं किं कुर्मः? प्रारम्भिकसमये वयं वदामः छात्राः व्याकरणमिति शब्दं श्रुत्वा न इच्छन्ति व्याकरणं पठितुं, संस्कृतं पठितुमपि न इच्छन्ति। संस्कृतं नाम किम् इत्युक्ते तत्र ते वदन्ति रामो रामो रामः पठति पठत पठन्ति इति। एतत् तेषां मनसि भवति एव। अतः किं भवति? प्रारम्भिकसमये शिक्षकः कथं साधुरूपेण प्रयोगं करोति रामशब्दं, तद्वदेव वयमपि शब्दं व्यवहारं कुर्मः इति ते विचिन्त्य एव अग्रे अपि ते पठितुमपि इच्छन्ति एव। व्याकरणरूपं। परवर्ती समये अस्ति सन्दर्भवाक्यं। विषय आलोचनसमये शिक्षकः श्लोकान् सुभाषितानि श्रावयति, तान् स्मृत्वा छात्रः स्वजीवने आचरति। सन्दर्भवाक्यम् इत्युक्ते यदा सः विषयं पाठयति, सन्दर्भः इत्युक्ते विषयेन सह सम्पर्कितः कश्चन भागः एव।
विषय आलोचनसमये भवति किं भवति, शिक्षकः श्लोकान् श्रावयति, सुभाषितानि श्रावयति, तान् सर्वान् स्मृत्वा इत्युक्ते स्मरणे स्थापयित्वा स्वजीवने एव आचरति, तदेव उच्यते सन्दर्भवाक्यम् इति। एतदासीत् चयनात्मकश्रवणस्य केचन अंशाः। चयनात्मकश्रवणं पञ्चभागेषु विभक्तः। एकं समस्यामूलकं, नूतनशब्दग्रहणं, संरचनात्मकपदः, व्याकरणरूपः, सन्दर्भवाक्यम्, एवं प्रकारेण पञ्चभागेषु विभक्त एव। श्रवणकौशलविकासस्य किम् उद्देश्यं भवति, एतदपि भिन्नं भिन्नं भवति एव, सर्वेषु स्थानेषु समानं न भवति। यथा प्राथमिकस्तरे किं भवति, अस्माकं मुख्यं न शिशुगीत श्रवणकौशलविकासार्थं वयं किं कर्तुं शक्नुमः इति वदति। प्राथमिकस्तरे शिशुगीतानि द्वारा वयं छात्राणां विकासं कर्तुं शक्नुमः, अभिनयगीतद्वारा भवितुमर्हति, हास्यवीरकथाद्वारा अपि श्रावयित्वा वयं छात्राणां श्रवणकौशलस्य विकासं कर्तुं शक्नुमः। माध्यमिकस्तरं प्रति यदा गच्छामः तत्र किञ्चित् इतोपि भिन्नं भवति। यथा माध्यमिकस्तरे किं भवति, शिक्षकः तत्र करुण, वीर, हास्य इत्यादि कथाः श्रावयितुमपि शक्नोति एव माध्यमिकस्तरे। तत्र उद्देश्यं किं भवति नाम एतत्तु द्वयं भवति, प्राथमिकस्तरे माध्यमिकस्तरे। प्राथमिकस्तरे विकासं कर्तुं वयं किं कर्तुं शक्नुमः, शिशुगीतम्, अभिनयगीतं, हास्यवीरकथा इत्यादि श्रावयितुं शक्नुमः। माध्यमिकस्तरे तत्र करुणवीरकथा, हास्य इत्यादि कथा श्रावयितुं शक्नुमः एव। अत्र उद्देश्यं किम् अस्ति, छात्राः सरलं शुद्धं च संस्कृतं वक्तुं यथा समर्थाः भवेयुः, सरले शुद्धे च संस्कृते स्वीयान् विचारान् प्रकटयितुं यथा प्रभवेयुः, तदेव अस्माकं लक्ष्यम् अस्ति। इत्युक्ते प्राथमिकस्तरे कथं विकासं छात्राणां कर्तुं शक्नुमः तत्तु ज्ञातवन्तः, पुनश्च अस्ति माध्यमिकस्तरे अपि कथं कर्तुं करणीयम् अस्माकं, तदेव इदानीं वयं ज्ञातवन्तः एव। उद्देश्यं किम् अस्ति नाम छात्राः सरलं संस्कृतं वदेत्, शुद्धं संस्कृतं वदेत्, स्वकीयं भावनाम् अपि तत्र विचारान् अपि तत्र प्रकटीकरणं कुर्यात् इति एव अस्माकम् उद्देश्यं भवति। इतोपि किम् अस्ति, छात्राणां मानसिकविकासः भवेत्। संस्कृतं शृणोति चेत् तस्य मानसिकविकासः अपि भवति। छात्राणां नूतनशब्दान् अर्थान् अपि जानन्ति। ये छात्राः सन्ति ते संस्कृतद्वारा शृण्वन्ति, संस्कृतभाषया शृण्वन्ति, तेन किं भवति, नूतनान् शब्दान् ते जानन्ति, पुनश्च तेषां शब्दकोशस्य अपि वृद्धिः भवति। शिक्षां प्रति तेषाम् आग्रहः वर्धते। यदा अहम् उदाहरणरूपेण वदामि, अहं महाविद्यालये इदानीं संस्कृतं संस्कृतेन पाठयामि, येन छात्राणाम् उत्साहः अपि आग्रहः अपि वर्धते, तेषाम् उच्चारणे अपि शुद्धता आगच्छति एव। परवर्तिसमये किं भवति, ते वादविवादेन छात्रस्वविचारान् तर्कान् च समुचितशैल्या प्रकटयितुं समर्थः भवति। परवर्तिसमये वादविवादः इत्युक्ते डिबेट् मध्ये भवतु अथवा यत्र कुत्रापि स्वस्य विचारान् तर्कान् अपि स तत्र किं प्रकटयितुमपि समर्थः भवति एव। एतत्तु आसीत् एव श्रवणकौशलसम्पर्के एव यत्किमपि आसीत् सामान्यरूपेण उद्देश्यं किं लाभदायकम् एतत् सर्वम्। इदानीं प्रश्नानां चर्चामेव कुर्मः एव। सामान्यश्रवणस्य विभागे अन्तर्भुक्तम् एकाग्रश्रवणं, सन्दर्भवाक्यश्रवणं, समस्यामूलकश्रवणं, व्याकरणरूपश्रवणं। समीचीनम् उत्तरं ये जानन्ति वक्तुं शक्नुवन्ति एव। अत्र सामान्यश्रवणस्य विभागे किम् अन्तर्भुक्तं भवति, अत्र पश्यामः चेत् सम्यक् विकल्पः भवति। सामान्यश्रवणं तु अस्माकं पञ्चभागेषु विभक्तः भवति एव। एतत् तु सर्वेषामेव ज्ञानम् अस्ति एव। प्रारम्भिकसमये अस्ति पर्याप्तश्रवणं, परवर्तिसमये भवति शान्तचित्तश्रवणम्, एकाग्रश्रवणम्, अनौपचारिकश्रवणं, बाधाहीनश्रवणम्। अतः सामान्यश्रवणस्य विभागे के आगच्छन्ति, अत्र एकाग्रश्रवणमेव आगच्छति। परवर्ती प्रश्नम्, अनौपचारिकश्रवणं किं, विषय अतिरिक्तं परन्तु पाठ्यसम्बन्धी, एकाग्रचित्तं, शब्दप्रदूषणं विना श्रवणं, पर्याप्तश्रवणं। पश्यामः चेत् अत्र समीचीनविकल्पः प्रथमविकल्पे भवति विषय अतिरिक्तं परन्तु पाठ्यसम्बन्धी इति। परवर्ती अस्ति किं चयनात्मकश्रवणस्य अन्तर्गतं भवति, नूतनशब्दग्रहणं, बहुवारं श्रवणं, शान्तचित्तश्रवणं, बाधाहीनश्रवणं। चयनात्मकश्रवणस्य अन्तर्गतं किं भवति, चयनात्मकश्रवणमपि किं भवति, पञ्चभागेषु विभक्तः भवति। अत्र पञ्चभागेषु अस्ति समस्यामूलकं, नूतनशब्दग्रहणं, परवर्तिसमये अस्ति व्याकरणगतः, पुनश्च संरचनात्मक, पुनश्च सन्दर्भगत इति। अत्र वक्तुं शक्नुमः, अत्र चयनात्मकश्रवणस्य अन्तर्भुक्तं किं भवति इत्युक्ते नूतनशब्दग्रहणम् इति एव तत्रैव अंशः अस्ति। सम्यक् विकल्पः अत्र नूतनशब्दग्रहणम् इति भवति। एकं विषयं वारं वारं श्रवणं किम् इति उच्यते, समुचितविकल्पः पर्याप्तश्रवणम् इति। एकं विषयं यदि भवन्तः वारं वारं शृण्वन्ति तद् भवति पर्याप्तश्रवणम्। अनौपचारिकं विषय अतिरिक्त तद्भवति अनौपचारिक। एकाग्र इत्युक्ते एकाग्रचित्तेन सह यद् शृणुमः तदेव भवति। शान्तचित्त शिक्षकस्य पुरस्य उपविश्य यदि शृणुमः तद्भवति शान्तचित्तश्रवणम्।
अतः सम्यक् विकल्पः अत्र पर्याप्त इति भवति एव। परवर्ती प्रश्नं गच्छन्तु। एकाग्रश्रवणं डे श्रवणस्य अन्तर्भुक्तः। पर्याप्तश्रवणं, शान्तचित्तश्रवणं, सामान्यश्रवणम्, अनौपचारिकश्रवणं। श्रवणं तु मुख्यतः अस्माकं द्विविधम् अस्ति, सामान्यश्रवणम्, अन्यम् एकं भवति संरचनात्मकः इति। अत्र सम्यक् विकल्पः भवति सामान्यश्रवणम् इति। क्षम्यताम्। सम्यक् अग्रे गच्छामः परवर्ती प्रश्नं प्रति। विषयबहिर्भूतः किन्तु पाठसम्बन्धीय एतादृशश्रवणं किम् इति उच्यते। विषयबहिर्भूतः अस्ति किन्तु तथा पाठसम्बन्धी अस्ति, तादृशश्रवणं किम् इति उच्यते। शान्तचित्तश्रवणम् अथवा एकाग्रश्रवणम्, अनौपचारिकश्रवणम् अथवा बाधाहीनश्रवणं किम् उच्यते। अत्र पश्यामः चेत् सम्यक् विकल्पः भवति अत्र अनौपचारिकश्रवणम् इति। अत्र सम्यक् विकल्पः किं भवति, अनौपचारिकश्रवणमेव भवति एव। विषयबहिर्भूतः किन्तु किं भवति नाम पाठ्यसम्पर्कीय भवति एव। अन्तिमं प्रश्नं पश्यन्तु। शिशुगीतानि, अभिनयगीतानि, हास्यवीरकथाश्च कस्मिन् स्तरे पाठनीयं। शिशुगीतम्, अभिनयगीतं कुत्र वयं पाठयामः, प्राथमिकस्तरे एव। अतः सम्यक् विकल्पः भवति प्राथमिकस्तरे। मित्राणि, एतदेव अद्यतनसत्रम् आसीत्, यत्र वयं सम्पूर्णरूपेण श्रवणकौशलसम्पर्के चर्चां कृतवन्तः। अग्रे पुनश्च भाषणकौशलसम्पर्के चर्चां कुर्मः। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदेत् संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि, शुभरात्रि, पुनः मिलामः।